नमस्ते वर्ण रूपाय नमस्ते त्रिगुणात्मने वर्णादिनाम वेदाय वर्ण रूपाय नमः वर्णग्रहदेवता प्रवरुक्रमावाहनार्थम् आवाहयामि स्थापयामि पूजयामि हर नमस्ते वायुदेवाय त्रिगुणात्मने प्राणादिनाम वेदावरणरूपाय नमः वायुदेवता प्रवायुक्रमावाहनार्थम् आवाहयामि स्थापयामि पूजयामि हर सोमाय च सौम्याय च धनधनात्मनीश्वररूढाय जगन्नन्दकारणे कुबेरदेवता कुबेरग्रहमावाहनार्थम् आवाहयामि स्थापयामि पूजयामि शिवाय शान्ताय सच्चिदानन्दमूर्तये ईशान्याय नमस्तुभ्यं क्लेशनाशाय शम्भवे ईशानग्रहदेवता ईशानग्रहमावाहनार्थम् आवाहयामि स्थापयामि पूजयामि शिरसा प्रदक्षिणं समर्पयामि नमस्कारं करोमि सोमाय च रुद्राय च नमस्म्राय च रुद्राय च नमः शृङ्गाय च पशुपते च नमः उग्राय च भीमाय च नमो अग्रे वदाय च धूरे वदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशवर्मः नमस्तारकाय च तारकाय च नमः शम्भवे च मयभवे च नमः शङ्कराय मयस्कराय च नमः कीर्त्याय च गुल्याय च नमः प्रियाय भार्याय नमः प्रतर्णाय च नमः पुरुषार्याय च उदाराय च शेषाय च धन्याय च नमः च प्रभावाय च दोन राऊंड मारलेले थांबावं येते